इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चंद शर्मा। आदौ मुख्य वार्ताः। प्रधानमंत्री श्री नरेन्द्र मोदी अद्यारभ्य दिनत्रयं यावत् गुजरात यात्रां विधास्यति। यात्रावधौ श्री नरेन्द्र मोदी नैकासां परियोजनानां लोकार्पणं शुभारम्भं च विधास्यति। केन्द्रीयः गृहमन्त्री अमितशाहः अद्य सायंकाले असमस्य दरगाम स्थले आरक्षि अधीक्षकानां सम्मेलनम् एकं उद्घाटयिष्यति। पैगम्बर हजरत मोहम्मद इति तस्य जन्मोद्भव पर्व अद्य अशेषे हि देशे सोत्साहेन सोल्लासेन च आचर्यते। अपि च क्रीडावार्तासु भारत दक्षिण अफ्रीकयोः मध्ये अनुवर्तमानायाः एक दिवसीय क्रिकेट स्पर्धा मालिकायाः द्वितीया स्पर्धा अद्य रांची नगरे समायोजयिष्यते। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्य भावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु। सामाजिक दूरतां परिपालयन्तु। पाणिपादं च यथासमयं प्रक्षालयन्तु। औषधमपि समवधानतापि। अथ वार्ताः विस्तारेण। प्रधानमंत्री श्री नरेन्द्र मोदी अद्यारभ्य दिनत्रयं यावत् गुजरात यात्रां विधास्यति। यात्रावधौ नरेन्द्र मोदी सार्ध चतुर्दश सहस्र कोटितोप्यधिक सम्मतानां परियोजनानां लोकार्पणं करिष्यति। प्रधानमंत्री श्री नरेन्द्र मोदी मेहसाणा स्थले नवशताधिक त्रिसहस्र कोटि मितानां नैकासां परियोजनानां लोकार्पणं शिलान्यासं च विधास्यति। एतस्मिन् एव अवसरे श्री मोदी मोधेश्वरी माता मन्दिरे दर्शनं विधाय मेहसाणा स्थानके सूर्य मन्दिरे अर्चनां करिष्यति। प्रधानमंत्री भरूच स्थले अष्ट सहस्र कोटि सम्मतानां परियोजनानां लोकार्पणं शिलान्यासं च विधास्यति। यत्र रसायन औषध विषयकाः परियोजनाः सम्मिलिताः सन्ति। श्रीमोदी शैक्षणिक संकुलस्य प्रथम चरणस्यापि उद्घाटनं करिष्यति। जामनगरे सिंचन विद्युत जलापूर्ति नागर अधोसंरचना सम्बद्धानां परियोजनानां लोकार्पणमपि प्रधानमंत्री श्री नरेन्द्र मोदी विधास्यति। केन्द्रीयः गृहमन्त्री अमितशाहः अद्य सायंकाले असमस्य दरगाम स्थले आरक्षि अधीक्षकानां सम्मेलनम् एकं उद्घाटयिष्यति। द्विदिवसीये एतस्मिन् सम्मेलने असम प्रदेशस्य आरक्षि अधीक्षकाः अन्ये वरिष्ठाः आरक्षि अधिकारिणश्च समुपस्थिताः भविष्यन्ति। गृहमन्त्री असम प्रदेशीय आरक्षिदलैः प्रस्तोष्यमाणं द्विचक्रिकायान प्रदर्शनं शारीरिक व्यायाम प्रदर्शनं चापि अवलोकयिष्यति। द्विदिवसीये एतस्मिन् सम्मेलने राज्यस्य विधि व्यवस्थां समेत्य नैकेषु विधि सम्मतेषु विषयेषु चर्चा सम्भाव्यते। गृहमन्त्री अमितशाहः अद्य प्रातः गुवाहाट्यां पूर्वोत्तर परिषद उपवेशने अपि भागं भजिष्यति। पैगम्बर हजरत मोहम्मद इत्येतस्य जन्मोद्भव पर्व अद्य अशेषे हि देशे सोत्साहेन सोल्लासेन च आचर्यते। पैगम्बर मोहम्मद इत्येतस्य जीवनं शिक्षां च अधिकृत्य मिलाद महफिल एवं सीरत सम्मेलनम् आयोज्यन्ते। अस्मिन् अवसरे मिलाद यात्रायाः आरम्भः दिल्ल्यां चारदीवारी इत्यतः प्रारभ्य जामा मस्जिद यावत् प्राप्स्यति। राष्ट्रपति पदासीना द्रौपदी मुर्मूः मिलाद उन नबी इत्यभिलक्ष्य देशवासिभ्यः वर्धापनानि दत्तवती। सा उक्तवती यत् पैगम्बर मोहम्मद इत्यमुना सर्वेभ्यः अपि दया सरलता सेवायाश्च सन्देशः प्रदत्तः आसीत्। उपराष्ट्रपतिः जगदीप धनकड़ः अपि जनेभ्यः शुभाशयाः दत्तवान्। अन्ते च क्रीडावार्तासु भारत दक्षिणाफ्रीकयोः मध्ये अनुवर्तमानायाः एकदिवसीय क्रिकेट स्पर्धा मालिकायाः द्वितीया स्पर्धा अद्य रांची नगरे समायोजयिष्यते। स्पर्धा एषा मध्याह्ने 1:30 वादने समारप्स्यते। इति वार्ताः।